सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। अथ श्रीमद्भागवतमाहात्म्ये तृतीयोऽध्यायः। नारद उवाच ज्ञानयज्ञं करिष्यामि सुखशास्त्रकथोज्ज्वलं भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः कुत्र कार्यो मया यज्ञस्थलं तदवाच्यतामिह महिमा सुखशास्त्रस्य वक्तव्यो वेदपारगैः कियद्भिर्दिवसैः श्राव्या श्रीमद्भागवती कथा को विधिस्तत्र कर्तव्यो ममेदं ब्रुवतामितः। कुमारावचु शृणु नारद वक्ष्यामो विनम्राय विवेकिने गंगाद्वारसमीपे तु तटमानन्दनामकं नाना ऋषिगणैर्जुष्टं देवसिद्धनिषेवितं नानातरुलताकीर्णं नवकोमलबालुकं रम्येकान्तदेशस्थं हेमपद्मसुसौरभं यत् समीपस्थजीवानां वैरं चेतासि न स्थितं ज्ञानयज्ञस्त्वया यत्र कर्तव्यो यप्रयत्नतः अपूर्वरसरूपा च कथा तत्र भविष्यति। पुरस्थं निर्बलं चैव जराजीर्णकलेवरं तद्वयं च पुरस्कृत्य भक्तिस्तत्रागमिष्यति। यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजेत् कथाशब्दं समाकर्य तन्त्रिकं तरुणायते। सूतुवाच एवमुक्त्वा कुमारास्ते नारदेन समं ततः गङ्गातटं समाजगमो कथापानाय सत्वरा। यदा यातास्तटं ते तु तदा कोलाहलोऽप्यभूत् भूर्लोके देवलोके च ब्रह्मलोके तथैव च श्रीमद्भागवत पीयूषपानाय रसलम्पटा धावन्तोऽप्याययुः सर्वे प्रथमं ये च वैष्णवा। भृगुर्वसिष्ठस्य वनस्य गौतमो मेधातिथिर्देवलदेवरातौ रामस्तथागाधिसुतश्च साकलो मृकण्डपुत्राजितपिप्पलादा योगेश्वरौ व्यासपराशरौ च छायासुको जाजलिजहनुमुख्या सर्वेऽप्यमे मुनिगणा सह पुत्रशिष्या स्वस्त्रीभिराययुरतिप्रणयेन युक्ता वेदान्तानि च वेदाश्च मन्त्रास्तन्त्राः समूर्तया दश सप्तपुराणानि दशशास्त्राणि तथा ययुः गङ्गाद्या सरितस्तत्र पुष्करादिसरांसि च क्षेत्राणि च दिशा सर्वा दण्डकादिवनानि च नागादयो योस्तत्र देवगन्धर्वदानवा गुरुत्वा तत्र नायातान् भृगु सम्बोध्य चानयत् दीक्षिता नारदेनाथ दत्तमासनमुत्तमं कुमारा वन्दिता सर्वै निषेदु कृष्णतत्परा वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदस्थितः एकभागे ऋषिगणास्तदन्यत्र दिवौकसः वेदोपनिषदोऽप्यन्यत्र तीर्थान्यत्र स्त्रियोऽन्यतः जयशब्दो नमः शब्दः शङ्खशब्दस्तथैव च चूर्णराजाप्रसूनानां निक्षेपः सुमहानभूत् विमानानि समारुह्य कियन्नो देवनायकाः कल्पवृक्षप्रसूनैस्तान् सर्वांस्तत्र समाकिरन्। सूतुवाच एवं तेष्वेकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यमुचिरे स्पष्टं नारदाय महात्मने। कुमारावचुः अदते वर्ण्यतेऽस्माभिर्महिमा सुखशास्त्रजः यस्य श्रवणमात्रेण मुक्तिः करतले स्थिता सदा सेव्या श्रीमद्भागवती कथा यस्य श्रवणमात्रेण हरिश्चित्तं समाश्रयेत्। ग्रन्थोऽष्टादशसाहस्रो द्वादशस्कन्धः समन्विता परीक्षित्सुखसंवादा शृणु भागवतं जयद तावत् संसारचक्रेऽस्मिन् भ्रमते ज्ञानतः पुमान् यावत् कर्णगता नास्ति सुखशास्त्रकथाक्षणं किं श्रुतैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहै
एकं भागवतं शास्त्रं मुक्तिदानेन गर्जति तथा भागवतस्यापि नित्यं भवति यदि गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च सुखशास्त्रकथायास्य कलां नार्हन्ति षोडशीम् तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधना यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः न गंगा न गया काशी पुष्करं न प्रयागकं सुखशास्त्रकथायाश्च फलेन समतां नयेत् श्लोकार्धं श्लोकपादं वा नित्यं भागवतोद्भवं पठस्व स्वमुखेनैव यदीच्छसि परां गतिम् वेदादिर्वेदमाता च पौरुषं सूक्तमेव च त्रयी भागवतं चैव द्वादशाक्षर एव च द्वादशात्मा प्रयागस्य कालः संवत्सरात्मकः ब्राह्मणाश्चाग्निहोत्रं च सुरद्भिर्द्वादशी तथा तुलसी च वसन्तश्च पुरुषोत्तम एव च एतेषां तत्त्वतः प्राज्ञैर्नः पृथग्भावयिष्यते यस्य भागवतं शास्त्रं वाचेदर्थतो निशं जन्मकोटिकृतं पापं नश्यते नात्र संशयः श्लोकार्धं श्लोकपादं वा पठेद् भागवतं च या नित्यं पुण्यं वाप्नोति राजसूयाश्वमेधयो उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैव धेनूनां सेवनं समम् अंतकाले तु येनैव श्रूयते सुखशास्त्रवाक् प्रीत्या तस्यैव वैकुण्ठं गोविन्दोऽपि प्रयच्छति हेमसिंहयुतं चैतद् वैष्णवाय ददाति च कृष्णेन सह सायुज्यं स पुमान् लभते ध्रुवम् आजन्ममात्रमपि येन सठेन किञ्चित् चित्तं विधाय सुखशास्त्रकथान् पीता चाण्डालवच्चिखरवद्वत तेन नीतं मिथ्या स्वजन्म जननी जनिदुःखभाजा जीवाच्छवो निगृहीतः सतु पापकर्म येन श्रुतं सुकथावचनं न किञ्चित् धिक्तं नरं पशुसमं भुविभाररूप मेवं वदन्ति देवदेव समाजमुख्या दुर्लभैव कथालोके श्रीमद्भागवतोद्भवा कोटिजन्मसमुत्थेन पुण्येनैव तु लभ्यते तेन योगनिधे धीमन् श्रोतव्यासा प्रयत्नता दिनानां नियमो नास्ति सर्वदा श्रवणं मतं सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मतम् असक्त्यात्वात् कलौ बोध्यो विशेषोऽत सुखाज्ञया मनोवृत्तिश्चयश्चैव नियमाचरणं तथा दीक्षां कर्तुं शक्यत्वात् सप्ताहश्रवणं मदम् श्रद्धाता श्रवणे नित्यं माघे तत्फलं सुखदेवेन सप्ताहश्रवणे कृतं मनसाश्चाजयाद्रोगात् पुंसां चैवायुषक्षयात् कलेर्दोष बहुत्वा च सप्ताहश्रवणं मतं यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं सप्ताहश्रवणे लभेत् यज्ञाद् गर्जति सप्ताहो गर्जति व्रतात् तपसो गर्जति प्रोक्तैस्तीर्थान् नित्यं हि गर्जति योगाद् गर्जति सप्ताहो ध्यानाद् ज्ञानाच्च गर्जति किं ब्रूमो गर्जनं तस्य रेरे गर्जति सौनकुवाच साश्चर्यमेतत्कथितं कथानकं ज्ञानादिधर्मान् विगण्य साम्प्रतं निःश्रेयसे भागवतं पुराणं जातं कुतो योगविदादिसूचकं सूतुवाच यदा कृष्णो धरा त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्य उद्भवो वाक्यमब्रवीत् उद्धवोवाच त्वं तु यास्यसि गोविन्दं भक्तकार्यं विधाय च मच्चित्ते महती चिन्ता तां श्रुत्वा सुखमावह आगतोऽयं कलिर्घोरो भविष्यति पुनः खला तत्सङ्गेनैव सन्तोऽपि गमिष्यन्तु ग्रतां यदा तदा भागवती भूमिर्गोरूपोऽयं कथाश्रयेत् अन्यो नादृश्यते त्राता तुत्तः कमललोचनः अतः सत्सोदयां कृत्वा भक्तवत्सलमाव्रज भक्तार्थं सगुणो जातो निराकारोऽपि चिन्मया तद्वियोगेन ते भक्ता कथं स्थास्यन्ति भूतले निर्गुणोपासने कष्टमतः किञ्चित् विचारय इत्युद्वचः स्मृत्वा प्रभासे चिन्तयद्धरी भक्तावलम्बनार्थाय किं विधेयं मयेति च स्वकीयं यद्भवेत् तेजस्तच्च भागवते ददात् तिरोधाय प्रविष्टोऽयं श्रीमद्भागवतार्वणं तेनेयं वाङ्मयी मूर्ति प्रत्यक्षा वर्तते हरि सेवनाश्रवणात् पाठात् दर्शनात् पापनाशिनी सप्ताहश्रवणं तेन सर्वेभ्योऽप्यधिकं कृतं साधनानि तिरस्कृत्य कलौ धर्मोऽप्यमीरितः
दुःख दारिद्र्य दौर्भाग्य पाप प्रक्षालनाय च काम क्रोध जयार्थं हि कलौ धर्मोऽप्यमीरिता अन्यथा वैष्णवी माया देवैरपि सुदुस्त्यजा कथं त्याज्या भवेत् पुंभिः सप्ताहोतः प्रकीर्तितः सूतुवाच एवं नगाः श्रवणेरुधर्मे प्रकाश्यमाने ऋषिभिः सभायाम् आश्चर्यमेकं समभूत् तदानीं तदुच्यते संसृणु सौनकत्वं भक्तिसुतौ तौ तरुणौ गृहीत्वा प्रेमैकरूपा सहसा विरासीत् श्रीकृष्ण गोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति तां चागतां भागवतार्थभूषां सुचारुवेषां ददृशुः सदस्या कथं प्रविष्टा कथमागतेयं मध्ये मुनीनामिति तर्कयन्ता ऊचुः कुमारा वचनं तदानीं तथार्थतो निष्पतिताधुनेयम् एवं गिरा सा समुता निशम्य सनत्कुमारं निजगादनम्रा भक्तिरुवाच भक्तिभिरद्यैव कुतास्मिन् पुष्टा कलिप्रणिष्टामि कथारसेन क्वाहं तिष्ठाम्यधुना ब्रुवन्तु ब्रह्मा इदं तां गिरिमुचिरेते भक्तेषु गोविन्दस्वरूपकर्त्री प्रेमैकधर्ती भवरोगहन्त्री सा त्वं च निष्ठस्य सुधैर्यसंश्रया निरन्तरं वैष्णवमानसानि ततोऽपि दोषा कलिजा इमे त्वां द्रष्टुं न शक्ता प्रभोऽपि लोके एवं तदाज्ञावसरोऽपि भक्तिस्तदा निषण्या हरिदासचित्ते सकलभुवनमध्ये निर्धनास्तोऽपि धन्या निवसति हृदये सां श्रीहरेर्भक्तिरेका हरिरपि निजलोकं सर्वथा तो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनद्या ब्रूमोद्यते किमधिकं महिमानमेवं ब्रह्मात्मकस्य भूय भवताविदस्य यः संश्रयान्निगदते लभते सुभक्त्वा श्रोतापि कृष्णसमतामलमन्यधर्मै। जय जय श्रीमद् पद्म पुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये भक्ति कष्ट निवर्तनम नाम तृतीयो पुष्पः श्री गोविंदार्पणमस्तु।